अपमानस्सु वर्जनः पवित्रेण विदर्शनिः यः पोदास पुनातु मा पुनन्तु मा देव जनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेद पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीद्यते अग्ने क्रत्वा क्रतो गुम्रनो यत्ते पवित्रवर्चिषि अग्ने विदधमन्तरा ब्रह्मवेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवे पुनते देव्यागात् यस्यै भक्तेस्तनवो वेदपृष्ठाः तया वदन्तः सधमाद्येषु वयज्ञस्यामपदयोरयीणाम् वैश्वानरो रश्मिभिर्मा पुनातो वातः प्राणेन शिरोमयो भोः या वा पृथिवी पयसा पयोभिः ऋतावरे यज्ञये मा पुनीता बृहद्भिः सवितस्त्रिभिः वरशिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहि मा येन देवा अपुनता येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्यते ऋषिभिः संहृतं रसम् सर्वगुं सपोतमश्नाति स्वरितं मातरिश्वना पावमानेर्यो अध्येति ऋषिभिः संहृतं रसम् तस्मै सरस्वती दुहे क्षीरं सर्पिर्मधोदकम् पावमाने स्वस्तयनेः सुदुघाहि पयस्वतीः ऋषिभिः संहृतो रसः ब्राह्मणे श्रमृतगुंहितम् पावमानेर्दिशन्तु नः इमल्लोकमथो अमुम् कामान् समर्थयन्तु नः देवे देवैः समाभृताः पावमाने स्वस्त्ययनेः सुदुघाहि घृतश्च्युतः ऋषिभिः संहृतो रसः ब्राह्मणे श्रमृतगुंहितम् येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रम् शतकोऽध्यामगुं हिरण्मयम् तेन ब्रह्मविदो वयम् भूतं ब्रह्म पुनीमहे इन्द्रस्वनेते सह मा पुनातो सोमः स्वस्त्या वरुणः समीत्या यमो राजा प्रमणाभिः पुनातु मा जातवेदामोर्जयं च पुनातो भोर्भुवः सुवः तच्छय्योरावृणीमहे गातुर्यज्ञाय गातुर्यज्ञपतये देवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति
शान्तिः भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोदानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयिलयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यम् त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सु वरो गणादे पूर्वमुच्चार्य वर्णादेस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितम् तारेण रुद्धम् एतत्तव मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुत्तररूपम् नादसन्धानम् सगुंहिता सन्धिः सैषा गणेश विद्या गणकर्षिः निजगायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् हृदयं च वरदं हस्ते निर्भ्राणम्
रक्तपुष्पैः सुपूजितम् भक्तानुकम्पिनम् देवम् जगत्कारणमच्युतम् आविर्भूतम् च दृष्ट्यादो प्रकृतेः पुरुषात् परम् एवम् ध्यायति यो नित्यम् स योगी योगिनाम् वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्त्रलम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः प्रजनने ब्रह्मातिष्ठतो पादयोर्विष्णुस्तिष्ठतो हस्तयोर्हरस्तिष्ठतो बाह्वोरिन्द्रस्तिष्ठतो जठरे अग्निस्तिष्ठतो हृदये शिवस्तिष्ठतो कण्ठे वसवस्तिष्ठन्तो वक्त्रे सरस्वती तिष्ठतो नासिकयोर्वायुस्तिष्ठतो नयनयोश्चन्द्रादित्यौ तिष्ठेताम् कर्णयोरश्विनौ तिष्ठेताम् ललाटे रुद्रास्तिष्ठन्तो मूर्ध्नादित्यास्तिष्ठन्तो शिरसि महादेवस्तिष्ठतो शिखायाम् वामदेवस्तिष्ठतो पृष्ठे पिनाके तिष्ठतो पुरतः शोणे तिष्ठतो पार्श्वयोः शिवाशङ्करौ तिष्ठेताम् सर्वतो वायुस्तिष्ठतो ततो बहिः सर्वतो अग्निर्ज्वालामाला परिवृतस्तिष्ठतो सर्वे शृङ्गेषु सर्वा देवताः स्थानम् तिष्ठन्तो मागुम् रक्षन्तो अस्मान् सर्वान् रक्षन्तो ॐ अग्निर्मे वाचिश्रितः वाग्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि वायुर्मे प्राणे श्रितः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषश्रितः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि श्रितः मनो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रिताः श्रोत्रगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पृथिवी मे शरीरे श्रिता शरीरगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ओषधिवनस्पतयो मे लोमसश्रिताः लोमानि हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि इन्द्रो मे बले श्रितः बलगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्ध्नि श्रितः मूर्धा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ईशानो मे मन्यो श्रितः मन्युर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आत्मा आत्मनि श्रितः
आत्मा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पुनर्मात्मा पुनरायुरागात् पुनः प्राणः पुनराकोतमागात् वैश्वानरो रश्मिभिर्मावृधानः अन्तस्तिष्ठत्वमृतस्य गोपाः आराधितो मनुष्यैस्तं सिद्धैर्देवासुरादिभिः आराधयामि भक्त्या त्वामाग्रहाण महेश्वर आत्मावहन्तु हरयस्य चेतसश्वेदैरश्वैः सह केतुमद्भिः वादाजवैर्मलमद्भिर्मनोजवैरायाहि शीघ्रं मम हव्याय शर्वो ईशानमावाहयामि स्वामिन् सर्वजगन्नाथ यावत् पूजावसानकम् तावत् त्वं प्रीतिभावेन लिङ्गेऽस्मिन् सन्निधिं कुरु अस्य श्रीरुद्रस्य प्रश्नस्य अनुष्टुप्छन्दः अघोर ऋषिः अमृतानुष्टुप्छन्दः श्रीसङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः स एष परमपुरुषस्तमृत्युञ्जय त्र्यम्बकरुद्रो देवता अग्निकृतजलमायामिष्टकायाम् सकलस्य रुद्राध्यायस्य श्रीरुद्रो देवता एका गायत्री छन्दः तिस्रोऽनुष्टुभः तिस्रः पङ्क्तयः सप्तानुष्टुभोऽग्ने जगत्यौ परमेष्ठे ऋषिः जगति छन्दः अस्माकं सर्वेषां समस्तपापक्षयार्थे न्यासे विनियोगः ॐ अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः ॐ दर्शपूर्णमासात्मने तर्जनेभ्यां नमः ॐ चातुर्मास्यात्मने मध्यमाभ्यां नमः ॐ निरूढविबन्धात्मने अनामिकाभ्यां नमः ॐ ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः ॐ सर्वकृतात्मने करतलकरपृष्ठाभ्यां नमः ॐ अग्निहोत्रात्मने हृदयाय नमः ॐ दर्शपूर्णमासात्मने शिरसे स्वाहा ॐ चातुर्मास्यात्मने शिखायै भटे ॐ निरूढविबन्धात्मने कवचायहम् ॐ ज्योतिष्ठोमात्मने नेत्रत्रयाय भूषणे ॐ सर्वकृतात्मने अस्त्राय भटे भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम् आपातालनभद्रान्तभवनब्रह्माण्डमालिस्वरज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः स्तोकाप्लुतमेकमीटमनिटं रुद्रानुवाकाञ्च बन्धाय दीप्सितदिद्धय ध्रुवपदं विप्रोभिषिञ्चेत् शिवम् ब्रह्माण्डव्याप्तदेहाभुजङ्गे कण्ठे कालाकपर्दावनशशिकलाष्टण्डको दण्डहस्ताः द्रक्षारुद्राक्षभूषाप्रणितभयः शाम्भवा मूर्तिभेदा रुद्राश्रीरुद्रसोक्तप्रकटितविभवानप्रयच्छन्द सौख्यम् कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्रमोदं चेतन्मे मनः शिवसङ्कल्पमस्तु शुद्धस्फटिकसङ्काशं शुद्धविद्याप्रदायकम् शुद्धं पूर्णं चिदानन्दं सदाशिवमहं भजे ॐ
सञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सोश्च मे प्रसोश्च मे धीरञ्च मे लयश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे देवातुश्च मे दीर्घायुत्वञ्च मे मित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सोषा च मे सुदिनञ्च मे इडादेवहोर्मनुर्यज्ञने बृहस्पतिरुत्था मदानि जगुंसि षद्विश्वे देवासोत्तमातः पृथिवीमा कर्मा माहि गुंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुत्यासुगुं शुश्रूषेण्यां मनुष्येभ्यस्तं वा देवा अवन्तु शोभायै पितरोनुमदन्तु ॐ शान्तिः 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 ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उदोदयिषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यातयिषः शिवतमा शिवं बभूवते धनुः शिवाशरभ्या यातवतया नो रुद्रमृडया याते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः यामिषम् गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रताम् कुरु माहि गुंसेः पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुम् सुमना असत् अध्यवोचदधिभक्ता प्रथमो दैव्योऽभिषगे अहेगश्च सर्वान् जम्भयान् सर्वाश्च यातु धान्यः असो यस्ताम्रो अरुण उत बभ्रस्तु मङ्गलः ये चैवागुम् रुद्रा अभितो दिक्षुश्चिदाः सहस्रशो वैशागुम्भेडयीमहे असौ यो वसर्पति नीलग्रीवो विलोहितः उदैरङ्गोपा अदृशन्नदृशन्नुदहार्यः उदैनम् विश्वाभूतानि सदृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्तारोहन्तेभ्यो करम् नमः प्रमुञ्च धन्वनस्त्वमुभयोरार्तियोर्ज्याम् याश्च ते हस्तैषवः पराता भगवो वपा अवतत्यथनुस्तगुं सहस्राक्षशतेषु ते निषेर्य शल्यानाम् मुखा शिवो नः सुमना भवा विद्यन्धनः कपर्दिनो विशल्यो बाणवागुम् उता अनेषन्नस्येषव आभुरस्य निषङ्गसिः याते हेतुर्वेणुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तमयक्ष्मया परिभुजा नमस्ते अस्तायुधाय नादताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्याम् तव धन्वने परिते धन्वनो हेतिरस्मान् गृणक्तु विश्वतः अथो ययिषुधिस्तवारे अस्मन्निधेहितम् श्रीशम्भवे नमः नमस्ते अस्तु
नमोऽस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाद्यरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय श्रीमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथाविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः तकुभाय निषङ्गिणे तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायोनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः श्रीकाव्यभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो नमो सिमद्भ्यो रक्तञ्जरद्भ्यः प्रगन्तानां पतये नमो नम उष्णेषिणे गिरिचराय कुलुञ्चानां पतये नमो नम इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नमः व्याधिनेभ्यो विविद्धन्तेभ्यश्च वो नमो नम उगणाभ्यस्त्रिगुंहतेभ्यश्च वो नमो नमो गत्सेभ्यो गत्सपतिभ्यश्च वो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमस्तेनाभ्यश्चेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नमः इषुरुद्भ्यो धन्वगद्भ्यश्च वो नमो नमो मृगयभ्यः शनेभ्यश्च वो नमो नमः शभ्यः शपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शितिभिष्टाय च नमो मेढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च
नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नम आजवे चाजिराय च नमः शीघ्राय च शेभ्याय च नम ऊर्म्याय चावस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरजाय च नमो मध्यमाय च बगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आशुषेणाय चाशुरथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो धृष्णवे च प्रभृशाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषु धिमते च नमस्तेष्णेषवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च वत्याय च नमः काट्याय च नीप्याय च नमः सोद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च भट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईध्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमः शङ्गाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेर्थ्याय च मूल्याय च नमः पार्याय च मार्याय च नमः प्रतरणाय चोत्तरणाय च नम आतार्याय च लाज्याय च नमः शस्याय च फेन्याय च नमः सिंहत्याय च प्रभाष्याय च नम हिरण्याय च प्रपथ्याय च नमः शिलाय च क्षयनाय च नमः कवर्तिने च पुरस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदय्याय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोरप्याय च नम ऊर्व्याय च सोर्म्यपर्ण्याय च पर्णशद्याय च नमो पगुरमाणाय चाभिघ्नते च नम आखिलते च प्रखिलते च नमो वक्किरिकेभ्यो देवानागुमृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः द्रापे अन्धतस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चनाममत् या ते रुद्रशिवा तनोः शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिम् यथा नः शमसद्विपदे चतुष्पदे विश्वं पुष्टङ्ग्रामे अस्मिन्ननातुरम् मृणानो रुद्रोतनो मयः
संस्कृते क्षयद्वीराय नमसा विधेमते यच्छञ्जयोष्टमनुराय ये पिता तदश्यामतवरुद्रप्रणीतौ मानो महान्तमुतमानो अर्धगम् मानवुक्षन्तमुतमानवुक्षितम् मानो मधे पितरम् वोतमातरम् प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभावितो वधेर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्नमुदपूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षायनो अधिदेव प्रोह्यताजनः शर्म यच्छद्विवरः स्वहेश्वरङ्गर्दसदैयुवानम् मृगन्नभीममुपहत्वमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः परिणो रुद्रस्य हेतुर्मृणत्वपरित्रेयस्य दुर्मतिरघायोः अवस्थिरा मघवद्भस्तनुश्रमेढस्तोकायतनयाय मृडया मेढुष्टमशिवतमशिवो नः सुमना भवा रमे वृक्ष आयुधम् निधाय गत्यम् वसान आचरपिनाकम् विभ्रदागहि विकीर्तनिलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुम् हेतयोऽन्यमस्मन्निव पन्तुताः सहस्राणि सहस्रधा बाहोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधे सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषागुं सहस्रयोजने वधन्वानि तन्मसे अस्मिन्महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्चिनिगण्ठाः शर्वा अधः क्षमाचलाः नीलग्रीवाश्चिनिगण्ठादिवगुं रुद्रा उपश्रिताः ये वृक्षेषु तस्मिन् जला नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्कपर्दिनः ये अन्येषु विविद्धन्ति पात्रेषु पिबतो जनान् ये पथाम् पथि रक्षय ऐलप्रदायव्युधः ये तीर्थानि प्रतरन्ति सृगावन्दोरिषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुंसहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणादश प्रतीचीर्दशो दीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृणयन्तु ते यं विष्मो यश्च नो द्वेष्टितं भोजम्भे दधामि त्र्यम्बकैर्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनामि मृत्योर्मुक्षेयमामृतात् यो रुद्रो अग्नौ यो अप्सु य ओषधेषु यो रुद्रो विश्वाभुवना विवेश तस्मै रुद्राय नमो अस्तु तमोष्टुहियस्तिषस्तु धन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वामहेधो मनसाय रुद्रं नमोभिर्देवमसुरन्दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्शनः एते सहस्रमेकं पाशा मृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे
मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व सदा शिवो अग्ना विष्णो सजोषसे मा वर्धन्तु वाङ्गिरः जुम्नेर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसतिश्च मे धेतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे ज्ञानश्च मे दुश्च मे चित्तञ्च महाधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च ओजश्च मे सहश्च आयुश्च मे जरा च आत्मा च मे तनोश्च मे शर्म च मे पद्म च मेऽङ्गानि च मे स्थानि च मे परोगुंसि च मे शरीराणि च मे ज्येष्ठं च महाधिपत्यं च मे मन्नश्च मे भावश्च मे मश्च मे म्भश्च मे हेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे पुष्पा च मे द्राभुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे तुषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुपथं च मरुद्धं च मरुद्धिश्च मे लिप्तं च मे लिप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियञ्च मे कामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सोश्च मे प्रदोश्च मे श्रीरञ्च मे लयश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे देवातश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सोषा च मे सुदिनञ्च मे ऊर्च मे सोमृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधु च मे सग्धिश्च मे सपेतिश्च मे कृशिश्च मे वृष्टिश्च मे जयत्रञ्च महोद्भिद्यञ्च मे रजिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे क्षतिश्च मे भूयवाश्च मे नञ्च मे क्षुज्ज मे व्रीहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गमश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे सीसञ्च मे त्रपुश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च महापश्च मे विरुधश्च ममोषधयश्च मे कृष्णवच्यञ्च मे कृष्णवच्यञ्च मे ग्राम्याश्च मे पशवारण्याश्च यज्ञेन कल्पन्तां वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसुज मे वसतिश्च मे कर्म च मे शक्तिश्च मेऽर्थश्च म एवश्च म इतिश्च मे गतिश्च मे
अग्निश्च मयिन्द्रश्च मे सोमश्च मयिन्द्रश्च मे सविता च मयिन्द्रश्च मे सरस्वती च मयिन्द्रश्च मे पूषा च मयिन्द्रश्च मे बृहस्पतिश्च मयिन्द्रश्च मे मित्रश्च मयिन्द्रश्च मे वरुणश्च मयिन्द्रश्च मे त्वष्टा च मयिन्द्रश्च मे धाता च मयिन्द्रश्च मे विष्णुश्च मयिन्द्रश्च मे श्रियो च मयिन्द्रश्च मे मरुतश्च मयिन्द्रश्च मे विश्वे च मे देव इन्द्रश्च मे पृथिवी च मयिन्द्रश्च मे अन्तरिक्षं च मयिन्द्रश्च मे द्यौश्च मयिन्द्रश्च मे दिशश्च मयिन्द्रश्च मे मूर्धा च मयिन्द्रश्च मे प्रजापतिश्च मयिन्द्रश्च मे गुंशश्च मे रश्मिश्च मेधाभ्यश्च मेधिपतिश्च म उपागुंशश्च मेऽन्तर्यामश्च मयीन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थे च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुदुग्रहाश्च मे दिग्राह्याश्च म ऐन्द्राग्न्यश्च मे वैश्वदेवश्च मे मरुत्पतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पार्थिवतश्च मे हार्योजनश्च मे इद्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्णियाश्च मे दुतश्च मे नमसाश्च मे ग्रावाणश्च मे स्वरमश्च म उपरवाश्च मे धिषवणे च मे द्रोणकरशश्च मे वायुव्यानि च मे पूतभृच्च माधमनीयश्च माग्नेध्रं च मे हविर्धानं च मे ग्रहाश्च मे सदश्च मे पुरोडाशाश्च मे वचताश्च मे वभृतश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मेऽश्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे योश्च मे शक्वरेरङ्गुलज्योतिषश्च मे यज्ञेन कल्पन्तामृच्च मे सामच मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुतश्च मे व्रतञ्च मे होरात्रयोर्दृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रविश्च मे त्रवी च मे दित्यवाच्च मे दित्योहि च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्योहि च मे पष्ठवाच्च मे पष्ठोहि च ममुक्षा च मे वशा च मर्षभश्च मे वेहश्च मे नड्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रै यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रथमश्च विजश्च त्रदुश्च सुवश्च मूर्धा च व्यष्टयश्चान्त्यायनश्चान्त्यश्च भौवनश्च भुवनश्चाधिपतिश्च ोर्मनुर्यज्ञनेर्बृहस्पतिरुक्था मदानि शगुंसि देवाः सोक्तवाचः पृथिवीमा कर्मा माहि गुंसेर्मधुमनिष्ये मधुजनिष्ये मधु वक्ष्यामि मधुमतेन् देवेभ्यो वाच
समुद्यासगं शुश्रूषेण्याम् मनुष्येभ्यस्तं मा देवा अवन्तु शोभाये पितरोऽनुमदन्तु ॐ शान्तिः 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 ॐ अग्निहोत्रात्मने हृदयाय नमः ॐ दर्शपूर्णमासात्मने शिरसे स्वाहा ॐ चातुर्मास्यात्मने शिखायै वशते ॐ निरूढप्रबलबन्धात्मने कवचाय हम् ॐ ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषटे ॐ सर्ववक्त्रात्मने हस्त्राय फटे भूर्भुवस्सरोमिति दिग्विमोकः शुद्धस्फटिकसङ्काशं शुद्धविद्याप्रदायकम् शुद्धं पूर्णं चिदानन्दं सदाशिवमहं भजे ॐ जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः स नः परिषदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओश्च पृथ्वे बहुलारभुर्वे भवातोकायतनयाय संयोः विश्वानि नो दुर्गः जातवेदस्यन्धन्ननावादुहितातिपर्षि अग्ने अत्रिमन्मनसारिणानोऽस्माकं बोध्यविता तनूनाम् ऋतनादितगुं सहमानमुग्रमग्निगुं हवेम परमात्सधस्थात् स नः परिषदति दुर्गाणि विश्वाक्षामद्देवो अधिदुरितात्यग्निः प्रदत्नोऽशिखमेभ्यो अध्वरेषु सनाच्च होतारव्यश्चतत्सि स्वाञ्चाग्ने तनुवं विप्रयस्वा स्वभ्यं च सौभगमायजस्व गोभिर्जुष्टमयजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम नागस्य पृष्ठमभिसंवसानो वैष्णवेल्लोकैहमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गः प्रचोदयात् ॐ संसमित्युपसे वृषन्नग्ने विश्वान्यर्या इळस्पदे समिध्यसे स नोमसोऽन्याभरा सङ्गच्छब्धं संवदध्वं संभोमनां सुजानताम् देवा भागं यथा पूर्वे सञ्जानाना उपासते समानो मन्त्रः समितिः समानी समानं मनः चित्तमेषाम् समानं मन्त्रमभिमन्त्रयेव समानेन वो हविषा जुहोमि समाने वागोतिः समाना हृदयानि वः समानमस्तु वो मनो यथा वस्तु सहासति ॐ नमो ब्रह्मणे नमो अस्तज्ञये नमः पृथिव्यै नमः ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ शान्तिः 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 आभिर्गेर्भिर्यजतो नमो नमाप्यायय हरिभो वर्धमानः यदा स्तोत्रभ्यो महिगोत्रारुजासि भो यष्टभाजो अधते स्याम ब्रह्म प्रावादिष्वदन्नो माहासीत् ॐ शान्तिः शान्तिः शान्तिः
नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय शिवाय ॐ नमः शिवाय
शिवराज महेश्वरा जय शङ्कर शिव शम्भो शिवराज महेश्वरा जय शङ्कर शिव शम्भो शिव